अस्मा अस्मै छच्छ्रदस्मै नरो नरोऽस्मै छच्छ्रदस्मै नरः अस्मै नरो नरोऽस्मा अस्मै नरो वचसे वचसे नरोऽस्मा अस्मै नरो वचसे नरो वचसे वचसे नरो नरो वचसे दधात न दधात न वचसे नरो नरो वचसे दधात न वचसे दधात न दधात न वचसे वचसे दधात न यद्यद्दधात न वचसे वचसे दधात न यत् दधात न यद्यद्दधात न दधात न यदाशीर्दाशीर्दा यद्दधात न दधात न यदाशीर्दा यदाशीर्दाशीर्दा यद्यदाशीर्दा दम्पते दम्पती आशीर्दा यद्यदाशीर्दा दम्पती आशीर्दा दम्पते दम्पते आशीर्दाशीर्दा दम्पते वामं वामं दम्पते आशीर्दाशीर्दा दम्पते वामम् आशीर्देत्याशीर्दा दम्पते वामं वामं दम्पते दम्पते वाममश्नुतो अश्नुतो वामं दम्पते दम्पते वाममश्नुतः दम्पते इति दम्पते वाममश्नुतो अश्नुतो वामं वाममश्नुतः अश्नुत इत्यश्नुतः पुमान् पुत्रः पुत्रः पुमान् पुमान् पुत्रो जायते जायते पुत्रः पुमान् पुमान् पुत्रो जायते पुत्रो जायते जायते पुत्रः पुत्रो जायते विन्दते विन्दते जायते पुत्रः पुत्रो जायते विन्दते जायते विन्दते विन्दते जायते जायते विन्दते वसु वसु विन्दते जायते जायते विन्दते वसु विन्दते वसु वसु विन्दते विन्दते वस्वधा वसु विन्दते विन्दते वस्वधा वस्वधा धवसु वस्वधा विश्वाः विश्वाः धवसु वस्वधा विश्वाः अधा विश्वाः विश्वाः धाधा विश्वाः रपो रपो विश्वाः धाधा विश्वाः रपः विश्वाः रपो रपो विश्वाः विश्वाः रपये धतये धते रपो विश्वाः विश्वाः रपये धते रपये धतये धते रपो रपये धते गृहे गृहये धते रपो रपये धते गृहे ये धते गृहे गृहये धतये धते गृहे गृह इति गृहे